दशकम् 88। प्रागेव आचार्यपुत्राकृति निशमनया स्वीयषट्सूनुवीक्षा काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्य तेनार्चितस्त्वं दातुशापाद् हिरण्यान्वितकशुपु भवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयताः पूर्वपुत्रान् मरीचेः। श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिला प्रापिततापसैः समेतः। गच्छन् द्विमूर्तिरुभयोः युगपन्निकेतम् एकेन भूरि विभवैः विहितोपचारः अन्येन तद्दिनभृतैश्च फलोदनाद्यैः तुल्यं प्रसेदित ददात च मुक्तिमाभ्यां भूयो तद्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्ध्याद् इति किल कथयन् विश्ववोढाप्यसोढाः। जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपदः प्रेक्षणे नेति मन्ये। नष्टावष्टास्य पुत्राः पुनरपि तव तु प्रेक्षया कष्टवादः स्पष्टो जातो जनानाम् अत तदवसरे द्वारकामापपार्थः। मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोधं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतसुतः सन्निवेक्षे कृशानुं मानी सत्त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्दानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे। याम्यामैन्द्रीं तथान्याः सुरवरनगरीन् विद्यया साध्य सद्यो मोघोद्योगपतिष्यन् हुतभुजे भवता सस्मितं वारितोऽभूत्। सार्धं तेन प्रतीचीं दिशमतिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरभरमतो चक्रदाम्ना निरुन्धन् चक्रांशु क्लिष्टदृष्टिं स्थितमत विजयं पश्य पश्येति वारां पारे त्वं प्राददर्शक किमपि हि तमसां दूरदूरं पदं ते। तत्रासीनं भुजङ्गादिपशयनतले दिव्यभूषायुधाध्यैः आवीतं पीतचेलं प्रतिनवजलद श्यामलं श्रीमदङ्गं मूर्तीनामीशितारं परमिहति सृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसखितो नेमिथ क्षेमरूपम्। युवां मामेव द्वौ अधिक विवृतान्तर्हिततया विभिन्नौ सन्द्रष्टुं स्वयमहमहार्षं द्विजसुतान् नयेतं द्रागेतान् इति खलु वितीर्णान् पुनरमून् द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषा। एवं नानाविहारैः जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यज्ञभेदैः अतुलविहृतिभिः प्रीणयन्नेन नेत्राः। भूभारक्षेपदम्भात् पदकमलजुषां मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजता रूषितस्त्वं व्यलासीः। प्रायेण द्वारवत्याम् अवृतदयितदा नारदस्त्वद्रसार्द्रः तस्माल्लेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधं भक्तानामग्रयाये स च खलु मतिमान् उद्धवस्त्वत्त एव प्राप्तो विज्ञानसारं सखिल जनहिता याधुनास्ते बदर्यां। सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग। प्रभृतिभिरतुलैः अश्रमैर्योगभेदैः। आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।